ययूर आरादिभिः दिव्यीराभरणैः विभूषितं स्वर्गादिसौख्यप्रदं नम्भोचापय शक्ति कुक्कुटदशं रक्ताङ्गरागां शुकम् ऐं ह्रीं श्रीं विद्याज्ञानक्रिया शक्तिस्वरूपिण्यायै स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शृण्वस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु योपां पुष्पं वेदा पुष्पवान् प्रजावान् क्षमान् भवति पुष्पवान् प्रजावान् क्षमान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति ओम राजाधिराजाय प्रदज्ञसायिने नमो वयं वै श्रवणाय कुर्महे समयं कामान् कामकामाय मत्यं कामेश्वरो वै श्रवणो ददातो कुबेराय वै श्रवणाय महाराजाय नमः वेदाश्वरप्रोक्तो वेदान् वेदप्रतिष्ठितः तस्याय परस्य महेश्वरः अंबिकायै नमो नमः सकलस्योपरिं मृत्योपचार नित्योपचार शक्योपचार मासोपचार सकल राजोपचार पूजान् समर्पयामि अंबिका प्रीत्यर्थे सकलस्योपरि धूपदीप नैवेद्यं निवेदयामि